अथ राहुस्तोत्रपाठः। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दष्ट्रो रक्तनेत्रो महोदरः 25 नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवला। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दष्ट्रो रक्तनेत्रो महोदरः 25 नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवला। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दष्ट्रो रक्तनेत्रो महोदरः 25 नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवला। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो घोररूपो महाबलः ग्रहपीडाकरो दष्ट्रो रक्तनेत्रो महोदरः 25 नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा। तस्य नश्यति केवला। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलाषुकः। कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्रो रक्तनेत्रो महोदरः 25 नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवला। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलाषुकः। कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्रो रक्तनेत्रो महोदरः 25 नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवला। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलाषुकः। कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्रो रक्तनेत्रो महोदरः 25 नामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवला। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः ग्रहराजसुधापायी राकातिथ्यभिलाषुकः। कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः विधुन्तुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्रो रक्तनेत्रो महोदरः। पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवला। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंही काचित्तनन्दनः। अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजसुधापायी राकातिथ्यभिलाषुकः। कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः। विधुन्तुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्रो रक्तनेत्रो महोदरः। पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवला। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंही काचित्तनन्दनः। अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजसुधापायी राकातिथ्यभिलाषुकः। कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः। विधुन्तुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्रो रक्तनेत्रो महोदरः। पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवला। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंही काचित्तनन्दनः। अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजसुधापायी राकातिथ्यभिलाषुकः। कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः। विधुन्तुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्रो रक्तनेत्रो महोदरः। पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवला। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंही काचित्तनन्दनः। अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजसुधापायी राकातिथ्यभिलाषुकः। कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः। विधुन्तुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्रो रक्तनेत्रो महोदरः। पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवला। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः। राहुर्दानवमन्त्री च सिंहिकाचित्तनन्दनः। अर्धकायः सदा क्रोधी चन्द्रादित्यविमर्दनः। रौद्रो रुद्रप्रियो दैत्यः स्वरभानुर्भानुभीतिदः। ग्रहराजसुधापायी राकातिथ्यभिलाषुकः। कालदृष्टिः कालरूपः श्रीकण्ठहृदयाश्रयः। विधुन्तुदः संहिकेयो घोररूपो महाबलः। ग्रहपीडाकरो दंष्ट्रो रक्तनेत्रो महोदरः। पञ्चविंशतिनामानि स्मृत्वा राहुं सदा नरः। यः पठेन्महती पीडा तस्य नश्यति केवला। आरोग्यं पुत्रमतुलां श्रियं धान्यं पशुंस्तथा ददाति राहुस्तस्मै यः पठेत् स्तोत्रमुत्तमं। सततं पठेत् यस्तु जीवेद्वर्षशतं नरः।